ఓం ఆపోహిష్టామయో భువస్థాన ఊర్జే దధాతన యావశివతమోరసస్తస్య భాజయతే హనః తస్మా అరంగమామవో యస్యక్షయాయ జన్మధా ఓం ఆప్యాయస్వ సಮೇತು తే విశ్వతః సోమవృష్ణీయం సద్యో జాతం ప్రపద్యామి సద్యో జాతాయ వై నమో నమః భవోద్భవాయ నమః క్షీరేణ స్నపయామి మహేరణాయ చక్షసే ఉషతీరివ మాతరః ఆపో జనయథాచనః దధిక్రావణ్ణో కారుషం జిష్ణోరస్వస్య వాజినః వామదేవాయ నమో జ్యేష్ఠాయ నమః శ్రేష్ఠాయ నమో రుద్రాయ నమః కాలాయ నమః కలవికరణాయ నమో బలవికరణాయ నమో బలాయ నమో బలప్రమథనాయ నమః సర్వభూతదమనాయ నమో మనోన్మనాయ నమః మహేరణాయ చక్షసే ఉషతీరివ మాతరః ఆపో జనయథాచనః జ్యోతిరసి తేజోసి దేవో వస్సవితోత్పునా త్వచ్ఛిద్రేణ పవిత్రేణ వసో సూర్యస్య రశ్మిభిః సర్వేభ్యః సర్వశర్వేభ్యో నమస్తే అస్తు రుద్రరూపేభ్యః ఆపోహిష్టామయో భువస్థాన ఊర్జే దధాతన योऽवश्यवतमोरसस्तस्य भाजयते हनः तस्मा अरङ्गमामभो यस्य क्षयाय जिन्वथा मधुवातार्तायते मधुक्षरन्ति सिन्धवः माध्वीर्नः सन्तोषधीः मधुनक्तमुतोषसि मधुमत्पार्थिवकुम्रजः मधुज्यौरस्तु नः पिता मधुमान्नो वनस्पतिर्मधुमागोऽस्तु सूर्यः माध्वीर्गावो भवन्तु नः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् गणपतिस्वामिने नमः मधुना स्नपयामि आपोहिष्ठामयो भुवस्थान ऊर्जे दधातन उषतीरिव मातरः तस्मा अरङ्गमामवो यस्य क्षयाय जिन्वथा आपो जनयथाचनः व्याय जन्मने स्वादुरिन्द्राय सुहवीतु नाम्ने स्वादुर्मित्राय वरुणाय वायवे बृहस्पतये मधुमागुं अदाभ्यः ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवो आपोहिष्टामयो भुवस्थान ऊर्जे दधातना महेरणाय चक्षसे योऽवश्यवतमोरसस्तस्य भाजयते हनः उषतीरिव मातरः तस्मा अरङ्गमामवो यस्य क्षयाय जिन्वथा आपो जनयथाचनः पुण्यायाश्च पुष्पिणीः बृहस्पतिप्रसूतास्तानो मुञ्चन्त्वगुंहसाः नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते अस्तु लम्बोदराय चुडु विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः
वते रुद्राय ओं नमस्ते रुद्रमन्यव उतो तैषवे नमः नमस्ते अस्तु धन्वने बाहुभ्यां तते नमः या तैषु शिवतमा शिवं बभूवते धनुः शिवाशरव्यायातवतया नो रुद्रमृडया याते रुद्रशिवा तनूरघोरा पापकाशिनी तया नस्तनुभाषन्तमया गिरिशन्ताभिचाकशीः यामिषुङ्गिरिशन्त हस्ते बिभर्ष्यस्तवे शिवाङ्गिरित्रदां कुरु माहि गुंसि पुरुषं जगत् शिवेन वचसा त्वा गिरिशाच्छावदामसि वक्ता प्रथमो दैव्यो सर्वाश्चयातु धान्यः असव्यो वसर्पदिनीलग्रि उदैनं विश्वाभूतानि सदृष्टो मृडयातिनः नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मीढुषे प्रमुञ्च धन्वनस्त्वमुभयोरार्त्नियोर्ज्याम् याश्च ते हस्तैषवः पराता भगवो वपा अवतत्यधनुस्त्वगुं सहस्राक्षसते शुधे निशीर्यशिल्यानां मुखा शिवो नः सुमना भवा विज्यन्धनुक्कपर्दिनो विशल्यो बाणवागुम् उता अनेशन्नस्येषव आभुरस्य निषङ्गतिः याते हेतिर्मेढुष्टमहस्ते बभूवते धनुः तया अस्मान् विश्वदस्त्वमयक्ष्मया परिभुजा नमस्ते अस्त्वायुधाय नातताय धृष्णवे उभाभ्यां तते नमो बाहुभ्यां तव धन्वने परिते धन्वनो हेतिरस्मान् वृणक्तु विश्वतः अथो य इषुधिस्तवारे अस्मन्निधेहितौ नमो हिरण्यबाहवेशे नान्ये दिशां च पतये नमो नमो वृक्षेभ्यो केशेभ्यः पशूनां पतये नमो नमः सस्मिञ्जराय त्विषीमते पथीनां पतये नमो नमो बभ्लुषा व्याधिनेन्नानां पतये नमो नमो हरिकेशायोपभीतिने पुष्टानां पतये नमो नमो भवस्य जगतां पतये नमो नमो रुद्राय तथा विने क्षेत्राणां पतये नमो नमः सूताय हन्त्याय वनानां नमो नमो रोहितायस्तपतये वृक्षाणां पतये नमो नमो मन्त्रिणे वाणिजाय कक्षाणां पतये नमो नमो भुवन्तये वारिवस्कृता औषधीनां पतये नमो नम उच्चैर्घोषाय क्रन्दयते पत्तीनां पतये नमो नमः कृत्स्नवीताय धावते सत्मनां पतये नमः नायनि व्याधिना व्याधिनीनां पतये नमो नमः ककुभाय निषङ्गिणे स्तेनानां पतये नमो नमो निषङ्गिण मते तस्कराणां पतये नमो नमो वञ्चते परिवञ्चते स्तायूनां पतये नमो नमो निचरवे परिचरायारण्यानां पतये नमस्रुकाविभ्यो जिघागुंसद्भ्यो मुष्णतां पतये नमो नमो सिमद्भ्यो नक्तञ्जरद्भ्यः प्रगु पतये नमो नम उष्णीषिणे गिरिचराय कुलुञ्जानां पतये नमो नम इषुमद्भ्यो धन्वाविभ्यश्च वो नमो नम आतन्वानेभ्यः प्रतिदधानेभ्यश्च वो नमो नम आयच्छद्भ्यो विसृजद्भ्यश्च वो नमो नमोऽस्यद्भ्यश्च वो नमो नम आसीनेभ्यः श्रीयानेभ्यश्च वो नमो नमः स्वपद्भ्यो जाग्रद्भ्यश्च वो नमो नमस्तिष्ठद्भ्यो धावद्भ्यश्च नमः सभाभ्यः सभापतिभ्यश्च वो नमो नमो अश्वेभ्यो अश्वपतिभ्यश्च वो नमः नमः व्याधिनीभ्यो विविध्यन्तीभ्यश्च वो नमो नमः उगणाभ्यस्त्रुगुंहतीभ्यश्च नमो कृत्सेभ्यो कृत्सपतिभ्यश्च वो नमो नमो व्रातेभ्यो व्रातपतिभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमो महद्भ्यः क्षुल्लकेभ्यश्च वो नमो नमो रथेभ्यो रथेभ्यश्च भ्यो रथपतिभ्यश्च वो नमो नमः सेनाभ्यः सेनानिभ्यश्च वो नमो नमः क्षत्रुभ्यः संग्रहीतृभ्यश्च वो नमो नमस्तक्षभ्यो रेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमः पुञ्जिष्टेभ्यो निषादेभ्यश्च वो नमो नमः इषुकृद्भ्यो वृद्भ्यश्च वो नमो नमो मृगैभ्यश्मनिभ्यश्च वो नमो नमश्वभ्यश्वपतिभ्यश्च वो नमः नमो भवाय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः कपर्दिने च व्युप्तकेशाय च नमः सहस्राक्षाय च
नमो गिरिशाय च तिपिविष्टाय च नमो मीढुष्टमाय चेषुमते च नमो ह्रस्वाय च वामनाय च नमो बृहते च वरुषीयसे च नमो वृद्धाय च ने च नमो अग्र्याय च प्रथमाय च नम आशवे चाचिराय च नमः शीयाय च शीभ्याय च नम ऊर्म्याय चावस्मन्याय च नमः स्रोतस्य द्वीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय चापरजाय च नमो मध्यमाय चापगल्भाय च नमो जघन्याय च बुध्नीय नमः सोऽभ्याय च प्रतिसर्याय च नमो याम्याय च क्षेम्याय च नमः उर्वर्याय च खल्याय च नमः श्लोक्याय चावसान्याय च नमो नमः श्रवाय च प्रतिश्रवाय च नमः आशुषेणाय च अशुरथाय च नमः शूराय चावभिन्धते च नमो ने च वरोधने च नमो बिल्मिने च कवचिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च हनन्याय च नमो धृष्णवे प्रमृषाय च नमो दूताय च प्रहिताय च नमो निषङ्गिणे चेषु धिमते च नमस्तीक्ष्णे शवे चायुधिने च नमः स्वायुधाय च सुधन्वन ज्याय च सरस्याय च नमो नाद्याय च वैशन्ताय च नमः कूप्याय च भट्याय च नमो वर्ष्याय च भर्ष्याय च नमो नमो वास्तव्याय च वास्तुपाय च नमः सोमाय च रुद्राय च नमस्ताम्राय च अरुणाय च नमः शङ्गाय च पशुपतये च नमः उग्र भीमाय च नमो अग्रे वधाय च दूरे वधाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नाराय नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमस्तीर्थ्याय च च नमः पार्याय च चोत्तरण तार्याय च लाद्याय च नमः शिष्प्याय च फेन्याय च नमः सिगत्याय च प्रवाक्याय च नम इरिण्याय च प्रपथ्याय च नमः किगुंशिलाय च क्षयणाय च नमः कपर्दिने च पुलस्तये च नमो ष्ट्याय च गृह्याय च नमस्तल्प्याय च गेक्याय च नमः काट्याय च पागुंसव्याय च रजस्याय च नमः शुष्क्याय च हरित्याय च नमो लोप्याय चोलप्याय च नमः ऊर्व्याय च सुय च नमः पर्ण्याय च पर्णसिद्ध्याय च नमोपकुरमाणाय चाभिघ्नते च नमः आख्यदते च प्रख्यदते च नमो वह्किरिकेभ्यो देवानागुंहृतयेभ्यो विक्षेणकेभ्यो नमो विचिन्वत्केभ्यो नम आनिरुहतेभ्यो नम आमीवत्केभ्यः द्रापे अन्धसस्पते दरिद्रन्नीललोहिता येषां पुरुषाणामेषां पशूनां माभेर्मा रोमो येषां किञ्चनाममतु याते रुद्रशिवा तनुः शिवा विश्वाः भेषजी शिवा रुद्रस्य भेषजी तया नो मृडजीवसे इमागो रुद्राय तपसे कवर्धिने क्षयद्वीराय प्रभरामहे मतिं यथा नश्यमसत्विपदे चतुष्पदे विश्वं पुष्टङ्ग्रामे अस्मिन्ननातुरं मृडानो रुद्रोतनो मयस्कृधि क्षयद्वीराय नमसा विधेमते यच्छञ्चयोश्च मनुरायते पिता तदस्याम तव रुद्रप्रणीतौ मानो महान्तमुतमानो अर्भकं मानवुक्षन्तमुतमानवुक्षितौ मानोऽवधेः पितरं मोत मातरं प्रियामानस्तनुवो रुद्ररीरिषः मानस्तोकेतनये मान आयुषमानो गोषुमानो अश्वेषुरीरिषः मीरान्मानो रुद्रभामितोऽवधेर्हविष्मन्तो नमसा विधेमते आरात्य नमस्मेते अस्तु रक्षा च नो अधि च देव ब्रूह्यधा च न शर्म यच्छद्विपरः स्तु हि श्रुतङ्गर्तसदङ्युवानं मृगन्न भीममुपहतृमुग्रम् मृडाचरित्रे रुद्रस्तवानो अन्यन्ते अस्मन्निव पन्तु सेनाः परिणो रुद्रस्य हेतिर्वृणक्तुपरित्वेषस्य दुर्मतिरघायोः अवस्थिरा मघवद्भ्यस्तनुष्वमेढ्भस्तोकायतनयाय मृडया मेढुष्टमशिवतमशिवो नः सुमना भव परमे वृक्ष आयुधन्निधाय कृत्तिं वसान आचरपिनाकं बिभ्रतागहि विकृतविलोहित नमस्ते अस्तु भगवः
यास्ते सहस्रगुं हेतयोऽन्यमस्मन्निवपन्तु ताः सहस्राणि सहस्रधा बाहुवोस्तव हेतयः तासामीशानो भगवः पराचीनामुखाकृधि सहस्राणि सहस्रशो ये रुद्रा अधिभूम्याम् तेषागुं सहस्रयोजने वधन्वानि तन्मसि अस्मिन्महत्यर्णवे अन्तरिक्षे भवा अधि नीलग्रीवा शितिकण्ठा आशर्वा अधः क्षमाचराः ये वृक्षेषु सस्पिञ्जरा नीलग्रीवा विलोहिताः ये भूतानामधिपतयो विशिखासक्कपर्दिनः ये अन्नेषु विविध्यन्ति पात्रेषु पिबतो जनान्नु ये पथाम्बधिरक्षय ऐलभृदा यव्युधः ये तीर्थानि प्रचरन्ति सृगावन्तो निषङ्गिणः य एतावन्तश्च भूयागुंसश्च दिशो रुद्राविदस्थिरे तेषागुं सहस्रयोजने वधन्वानि तन्मसि नमो रुद्रेभ्यो दश प्राचेर्दश दक्षिणा दश प्रतीचेर्दशोदीचेर्दशोर्ध्वास्तेभ्यो नमस्ते नो मृडयन्तु ते यन्द्विष्मो नो द्वेष्टितं वोजम्भे दधामि त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् यो रुद्रो अग्नौ यो अप्सु य ओषधीषु यो रुद्रो विश्वा भुवना विवेश तस्मै रुद्राय नमोऽस्तु एते सहस्रमैतं पाशा मृत्योमर्त्याय हन्तवे तानु यज्ञस्य मायया सर्वान् वयजामहे मृत्यवे स्वाहा प्राणानां ग्रन्थिरशरुद्रो मा विशान्तकः तेनान्येनाप्यायस्व नमो रुद्राय विष्णवे मृत्युर्मे पाहि सदाशिवोऽम् अग्ना विष्णु सजोषसे मा वर्धन्तु वाङ्गिरः जुम्नैर्वाजेभिरागतं वाजश्च मे प्रसवश्च मे प्रयतिश्च मे प्रसिद्धिश्च मे धीतिश्च मे कृतश्च मे स्वरश्च मे उदिश्च मे ज्योतिश्च मे शुभश्च मे प्राणश्च मे पानश्च मे व्यानश्च मे शुश्च मे चित्तञ्च म आधीतञ्च मे मनश्च मे चक्षुश्च मे श्रोत्रञ्च मे दक्षश्च मे बलञ्च म ओजश्च मे सहश्च म आयुश्च मे जरा च म आत्मा च मे मे वर्म च मेऽङ्गानि च मे स्थानि च मे परोगुंसि च मे शरीराणि च मे ज्येष्ठ्यं च म आधिपत्यं च मे मन्युश्च मे भामश्च मे मश्च मेऽम्भश्च मे जेमा च मे महिमा च मे वरिमा च मे प्रतिमा च मे वर्ष्मा द्राघुया च मे वृद्धं च मे वृद्धिश्च मे सत्यं च मे श्रद्धा च मे जगच्च मे धनं च मे वशश्च मे त्विषिश्च मे क्रीडा च मे मोदश्च मे जनिष्यमाणं च मे सूक्तं च मे सुकृतं च मे वित्तं च मे वेद्यं च मे भूतं च मे भविष्यच्च मे सुगं च मे सुपथं च म अर्धं च म दञ्च मे क्लुप्तिश्च मे मतिश्च मे सुमतिश्च मे शञ्च मे मयश्च मे प्रियञ्च मे नुकामश्च मे कामश्च मे सौमनसश्च मे भद्रं च मे श्रेयश्च मे वस्यश्च मे यशश्च मे भगश्च मे द्रविणं यन्ता च मे धर्ता च मे क्षेमश्च मे धृतिश्च मे विश्वञ्च मे महश्च मे संविच्च मे ज्ञात्रञ्च मे सूश्च मे प्रसूश्च मे सीरञ्च मे अर्तञ्च मे मृतञ्च मे यक्ष्मञ्च मे नामैश्च मे जीवातुश्च मे दीर्घायुत्वञ्च मे नमित्रञ्च मे भयञ्च मे सुगञ्च मे शयनञ्च मे सूषा च मे सुदिनञ्च मे ऊर्क्च मे सूनृता च मे पयश्च मे रसश्च मे घृतञ्च मे मधु च मे सग्धिश्च मे सपीतिश्च मे कृषिश्च मे वृष्टिश्च मे जैत्रञ्च द्यञ्च मे रयिश्च मे रायश्च मे पुष्टञ्च मे पुष्टिश्च मे विभुच मे प्रभुच मे बहुच मे भूयश्च मे पूर्णञ्च मे पूर्णतरञ्च मे क्षितिश्च मे कूयवाश्च मेऽन्नञ्च मे व्रेहयश्च मे यवाश्च मे माशाश्च मे तिलाश्च मे मुद्गाश्च मे खल्वाश्च मे गोधूमाश्च मे मसुराश्च मे प्रियङ्गवश्च मे णवश्च मे श्याश्च मे निवाराश्च मे अश्माच मे मृत्तिका च मे गिरयश्च मे पर्वताश्च मे सिगदाश्च मे वनस्पतयश्च मे
कृष्टपत्यञ्च मे ग्राम्याश्च मे पशव आरण्याश्च यज्ञेन कल्पन्तां भित्तञ्च मे वित्तिश्च मे भूतञ्च मे भूतिश्च मे वसतिश्च मे कर्म च मे शक्तिश्च मेऽर्थश्च म एमश्च म इतिश्च मे गतिश्च मे अग्नि सविता च म इन्द्रश्च मे सरस्वती च म इन्द्रश्च मे पूषा च म इन्द्रश्च मे बृहस्पतिश्च म मित्रश्च म इन्द्रश्च मे वरुणश्च म इन्द्रश्च मे त्वष्टा च म इन्द्रश्च मे धाता च म इन्द्रश्च मे विष्णुश्च म इन्द्रश्च मे विष्णुश्च मे मरुतश्च म इन्द्रश्च मे विश्वे च मे देवा इन्द्रश्च मे पृथिवी च म इन्द्रश्च मे अन्तरिक्षं च म जौश्च म इन्द्रश्च मे दिशश्च म इन्द्रश्च मे मूर्धा च म इन्द्रश्च मे प्रजापतिश्च म इन्द्रश्च मे अगुंशुश्च मे रश्मिश्च मे दाभ्यश्च मे धिपतिश्च म उपागुंशुश्च मेऽन्तर्यामश्च म ऐन्द्रवायवश्च मे मैत्र आश्विनश्च मे प्रतिप्रस्थानश्च मे शुक्रश्च मे मन्थी च म आग्रयणश्च मे वैश्वदेवश्च मे ध्रुवश्च मे वैश्वानरश्च मर्तुग्रहाश्च मे तिग्राह्या च म इन्द्राग्निश्च मे वैश्वदेवश्च मे मरुत्वतीयाश्च मे माहेन्द्रश्च म आदित्यश्च मे सावित्रश्च मे सारस्वतश्च मे पौष्णश्च मे पात्नीवतश्च मे हार्योजनश्च मे मेरिश्च मे धिष्णियाश्च मे सृजश्च मे चमसाश्च मे ग्रावाणश्च मे स्वरवश्च मोपरवाश्च मे धिषवणे च मे द्रोणकलशश्च मे वायव्यान् च मे पूतभृच्च म नीयश्च म आग्नेध्रञ्च मे हविर्धानञ्च मे गृहाश्च मे सदश्च मे पुरोडाशाश्च मे पचदाश्च मे अवबृधश्च मे स्वगाकारश्च मे अग्निश्च मे घर्मश्च मे अर्कश्च मे सूर्यश्च मे प्राणश्च मे अश्वमेधश्च मे पृथिवी च मे दितिश्च मे जौश्च मे शक्वरीरङ्गुलयोदिशश्च मे यज्ञेन कल्पन्तामृक्ष मे साम च मे स्तोमश्च मे जुश्च मे दीक्षा च मे तपश्च म अर्तुश्च मे व्रतञ्च मे अद्रधन्तरे च मे यज्ञेन कल्पेताम् गर्भाश्च मे वत्साश्च मे त्रियविश्च मे त्रियवी च मे दित्यवाट्य मे दित्यौही च मे पञ्चाविश्च मे पञ्च त्रिवत्सश्च मे त्रिवत्सा च मे तुर्यवाट्य मे तुर्यौही च मे पष्ठवाच्च मे पष्टौही च म उक्षा च मे वशा च म अर्षभश्च मे वेह अनड्वाञ्च मे धेनुश्च म आयुर्यज्ञेन कल्पतां प्राणो यज्ञेन कल्पतामपानो कल्पतां व्यानो यज्ञेन कल्पतां चक्षुर्यज्ञेन कल्पता गुश्रोत्रं यज्ञेन कल्पतां मनो यज्ञेन कल्पता यज्ञेन कल्पतामात्मा यज्ञेन कल्पतां यज्ञो यज्ञेन कल्पताम् एका च मे तिस्रश्च मे पञ्च च मे सप्त च मे नव च मे एकादश च मे त्रयोदश च मे पञ्चदश च मे सप्तदश च मे नवदश च मे एकविंशतिश्च मे सप्तविंशतिश्च मे नवविंशतिश्च मे एकत्रिंशच्च मे त्रयस्त्रिंशच्च मे चतस्रश्च मे अष्टौ च मे द्वादश च मे षोडश च मे विंशतिश्च मे चतुर्विंशतिश्च मे अष्टाविंशतिश्च मे द्वात्रिंशच्च मे षट्त्रिंशच्च मे चत्वारिंशच्च मे चतुश्चत्वारिंशच्च मे अष्टाचत्वारिंशच्च मे वाजश्च प्रसवश्चापिजश्च क्रतुश्च चतुवश्च मूर्धा च व्यष्णियश्चान्त्या चान्त्यश्च भुवनश्च भुवनश्चाधिपतिश्च इडादे बहूर्मनुर्यज्ञनिर्बृहस्पतिरुक्था मदानिशगुंशद्विश्वे देवासूक्तवाच पृथिवीमातर्मधुमनिष्ये मधुजनिष्ये मधुवक्ष्यामि मधुवदिष्यामि मधुमतीन् देवेभ्यो वाचमुद्यासगं शुश्रूषेण्या येभ्यस्तम्मा देवा अवन्तु शोभायै पितरो नु मदन्तु ओम शांति शांति शांतिः तच्छंयोरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु भेषजं शन्नोऽस्तद्विपदे शञ्चतुष्पदे सहस्रशीर्षा पुरुषः अतोज्गायागुश्च पूरुषः पादोऽस्य विश्वाभूतानि त्रिपादस्यामृतं दिवि त्रिपादोर्ध्वौदैत्पुरुषः पादोऽस्येह भवात् पुनः ततो विस्मन्यक्रामत्
शासनानशने अभि तस्माद्विराड जायत विराजो अधिपूरुषः स जातो पश्चात् भूमिमथो पुरः यत्पुरुषेण हविषा देवा यज्ञमतन्वत वसन्तोऽस्यासीदाज्ञो ग्रीष्म युध्मः शरद्धविः सप्तास्यासन् परिधयः त्रिसप्त समिधः कृताः देवा यद्यज्ञन्तन्वानाः अबध्नन् पुरुषं पशुं तं यज्ञं बरुहिषि प्रोक्षन्नु पुरुषं जातमग्रतः तेन देवा यजन्त साध्या ऋषयश्च ये तस्माद्यज्ञात् सर्वहुतः संवृतं पृषदाज्यं पशुगुस्तागुश्चक्रे वायव्यानु आरण्यान् ग्राम्याश्च ये तस्माद्यज्ञात् सर्वहुतः अर्चस्सामान्य जज्ञिरे छन्दागुंसि जज्ञिरे तस्मात् यजुस्तस्मादजायत तस्मादश्वा जायन्त एकेचो भयादतः गावो जज्ञिरे तस्मात् तस्माज्जाता अजावयः यत्पुरुषं यददुः कतिधा व्यकल्पयन् मुखं किमस्य कौ बाहु कावूरूपादा उच्येते ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यः कृतः यद्वैश्यः पद्भ्यागुं शूद्रो अजायत चन्द्रमा मनसो जातः चक्षुः सूर्यो अजायत मुखादिन्द्रश्चाग्निश्च प्राणाद्वायुरजायत नाभ्या आसीदन्तरिक्षं शीर्ष्णोज्जौ समवर्तत पद्भ्यां भूमिर्दिशश्रोत्रात् तथा लोकागुम् अकल्पयन् वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसस्तु पारे सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वाभिवदनु यदास्ते धाता पुरस्ताद्यमुदा जहारा शक्रप्रविद्वान् प्रतिहश्च दस्रः तमेवं विद्वानमृत इह भवति नान्यः पन्था अयनाय विद्यते यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्यासन् ते हनाकम् यत्र पूर्वे साध्याः सन्ति देवाः नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममापः तां मावह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयङ्गामश्वं पुरुषानहम् अश्वपूर्वां रथमध्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुपह्वये श्रीर्मा देवी जुषतां कांसोऽस्मितां हिरण्यप्राकारामार्द्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णान्तामिहोपह्वये श्रियं सा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणमहं प्रपद्ये अलक्ष्मीर्मे नश्यतां त्वां वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोत बिल्वः तस्य फलानि तपसानुदन्तु मायान्तरायाश्च बाह्या अलक्ष्मीः उपैतुमान् देवसखः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमूर्धिं ददातु मे क्षुत्पिपासामलान् ज्येष्ठामलक्ष्मीर्नाशयाम्यहम् सर्वान् निर्णुद मे गृहात् गन्धद्वारान् दुराधरुषां नित्यपुष्टां करीषिणीं ईश्वरीगं सर्वभूतानां तामिहोपह्वये श्रियं मनसः काममाकूतिं वाचः सत्यमशीमहि पशूनां रूपमन्नस्य कर्दमेन प्रजा भूता मयि सम्भव कर्दमा श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपस्रजन्तु स्निग्धानि चिक्लीतवस मे गृहे निजदेवीं मातरं श्रियं वासय मे कुले आर्द्रां पुष्करणीं पुष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो ममावह आर्द्रां यःकरणीं यष्टिं पिङ्गळां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह तां मावह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्योऽश्वान् विन्देयं पुरुषानहं महादेव्यै च विद्महे विष्णुपदे धीमहि
तन्नो लक्ष्मी प्रचोदयात् ओं भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाख्यभिर्यजत्राः स्थिरैरङ्गैस्तुष्टुवागुंसस्तनूभिः विषेम देवहितं यदायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति न पूषा विश्ववेदाः स्वस्ति न अरिक्षो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्ददातु ओं शान्ति शान्ति शान्तिः ओं लं नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि पश्चात्तातु अवपुरस्तातु अवोत्तरात्तातु अवदक्षिणात्तातु अवचोर्ध्वात्ता अवाधरात्तातु सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिद्द्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगर्दन्त्वत्तो जायते सर्वं जगर्दन्त्वत्तस्तिष्ठति सर्वं जगर्दन्त्वयि लयमेष्यति जगर्दन्त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं देहत्रय त्वं कालत्रयातीतः त्वं मूलाधारे स्थितोऽसि नित्यं गणादीन् पूर्वमुच्चार्य वर्णादीन् तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलतारेण रुद्धं एतत्तव मनुस्वरूपं गकार उर्वरूपं मकारो मध्यमरूपम् अनुस्वारस्यान्त्यरूपं बिन्दुरुत्तररूपं नादस्सन्धानं संहिता सन्धिः सैषा विद्यागणकरुषेण जरुद्गायत्री छन्दः श्रीमहागणपतिर्देवता ॐ गं गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् चतुर्हस्तं पाशमङ्कुशधारिणं रथं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शोर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः जगत्कारणमच्युतम् आविर्भूतं च दृष्ट्यादौ प्रकृतेः पुरुषात् परं एवं ध्यायति योन्नित्यं स योगी योगिनां वरः ॐ नमो व्रातपतये नमो नमः प्रमथपतये नमस्ते अस्तु लम्बोदराय एकदन्ताय विघ्नविनाशने शिवसुताय श्रीवरदमूर्तये नमो नमः ॐ लं नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यम् अर्थं वच्मि सत्यं वच्मि अवत्वं माम् अवक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुज अवश्चात्तातौ पुरस्तातवोत्तरात्तातव दक्षिणात्तातव चोर्ध्वात्तातु अवाधरात्तातु सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं जन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगर्दन्त्वत्तो जायते सर्वं जगर्दन्त्वत्तस्तिष्ठति सर्वं जगर्दन्त्वयि लयमेष्यति सर्वं जगर्दन्त्वयि प्रच्येते त्वं भूमिरापो नवातुं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारे स्थितोऽसि नित्यं त्वं रुद्रस्त्वमिन्द्रस्त्वमग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवस्सु वरों गणादीन् पूर्वमुच्चार्य वर्णादीन् अनुस्वारपरतरहार्धेन्दुलसितं तारेण रुद्धं एतत्तव मनुस्वरूपं गकारः पूर्वरूपमकारो मध्यमरूपमनुस्वारस्यान्त्यरूपं बिन्दुरुत्तररूपं नादस्सन्धानं संहिता सैषा गणेश विद्यागणकरुषेण जरुद्गायत्री छन्दः श्रीमहागणपतिर्देवता ॐ गं गणपतये नमः एकदन्ताय विद्महे पुष्पैस्तुभूषितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च दृष्ट्यादौ प्रकृतेः पुरुषात् परं एवं ध्यायति स योगी योगिनां वरः नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते अस्तु लम्बोदराय एकदन्ताय विघ्नविनाशिने शिवसुताय वरदमूर्तये नमो नमः ॐ लं नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि ख्यादात्मासि नित्यम् अर्थं वच्मि सत्यं वच्मि अवत्वं माम् अवक्तारम् अवश्रोतारम् अवधाता
आनन्दमयि त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञा श्रीसर्वं जगर्दं त्वत्तो जायते सर्वं जगर्दं त्वत्तस्तिष्ठति सर्वं जगर्दं त्वयिलयमेष्यति सर्वं जगर्दं त्वयि प्रच्येति त्वं भूमिरापो नलो निलो नभः वारिवाक्पदानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारे स्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः नित्यं त्वं ब्रह्मा त्वं विष्णुत्वं रुद्रत्वमिन्द्रत्वम् अग्नित्वं वायुत्वं सूर्यत्वं चन्द्रमा त्वं ब्रह्म भूर्भुवस्सु परों गणादीन् पूर्वमुच्चार्य वर्णादीन् तदनन्तरम् अनुस्वारपरतरहार्धेन्दुलसितन्तारेण रुद्धं यतत्तवम् गकारपूर्वरूपमकारो मध्यमरूपम् अनुस्वारस्यान्त्यरूपं बिन्दुरुत्तररूपं नारसन्धानं संहिता सन्धिः सैषा गणेश विद्यागणकरुषेण चरुद्गायत्रे छन्दः श्रीमहागणपतिर्देवता ॐ गं गण एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमङ्कुशधारणं रथं च वरदं हस्तैर्बिभ्राणं मोषकध्वजं रक्तं लम्बोदरं शोर्पकर्णकं रक्तवासं रक्तगन्धानुलिप्ता स्पैस्तुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च दृष्ट्यादौ प्रकृते पुरुषात् परं नवधपतये नमस्ते स्तुलम्बोदराय एकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः ॐ लं नमस्ते त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यम् अर्थं वच्मि सत्यं वच्मि माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुजानमवशिष्यम् अवपश्चात्तात् पुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं जन्मयः न मे त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगर्दं त्वत्तो जायते सर्वं जगर्दं त्वत्तस्तिष्ठति सर्वं जगर्दं त्वयिलयमेष्यति जगर्दं त्वयि प्रच्येते त्वं भूमिरापो नलो निलो नभः त्वं चत्वारिवाक्पदानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं स्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वाङ्योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुत्वं रुद्रत्वमिन्द्रत्वम् अग्नित्वं वायुत्वं सूर्यत्वं चन्द्रमा त्वं ब्रह्म भूर्भुवस्सुवर इन् पूर्वमुच्चार्य वर्णादीन् तदनन्तरम् अनुस्वारपरतरहार्धेन्दुलसितन्तारेण रुद्धम् स्वारस्यान्त्यरूपं बिन्दुरुत्तररूपं नारसन्धानं संहिता सन्धिः सैषा गणेश विद्यागणकरुषेण जगद्गायत्री छन्दः श्रीमहागणपतिर्देवता ॐ गं गणपतये नमः दाय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रथं च वरदं हस्तैर्बिभ्राणं मूषकोत्थितं रक्तं लम्बोदरं शोत्पकर्णकं रक्तवासं दारुलिप्ताङ्गं रक्तपुष्पैस्तभूषितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च दृष्ट्यादौ प्रवृते पुरुषात् परं एवं ध्यायते नित्यं स योगी योगिनां वरान् नाथपतये नमो गणपतये नमः प्रमथपतये नमस्ते स्तुलम्बोदराय एकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः ॐ लं नमस्ते त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यम् अर्थं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवधातारम् अवानुजानमवशिष्यम् पश्चात्तात् पुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं त्वमानन्दमयि त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगर्दं त्वयिलयमेष्यति सर्वं जगर्दं त्वयि प्रच्येते त्वं भूमिरापो नलो निलो नभः त्वं चत्वारिवाक् त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मालाधारस्ततो नित्यं त्वं शक्तित्रयात्मकः त्वाङ्योगिनो ध्यायन्ति नित्यं त्वं विष्णुत्वं रुद्रत्वमिन्द्रत्वम् अग्नित्वं वायुत्वं सूर्यस्त्वं चन्द्रमा त्वं ब्रह्म भूर्भुवस्सुवरं गणादीन् पूर्वमुच्चार्य वर्णादीन् तदनन्तरं परतरहार्धेन्दुलसितन्तारेण रुद्धं ये तत्तवमनुस्वरूपं गकारपूर्वरूपमकारो मध्यमरूपम् अनुस्वारस्यान्त्यरूपम् उत्तररूपं नारसन्धानं संहिता सन्धिः सैषा गणेश विद्यागणकरुषेण चरुद्गायत्रे छन्दः श्रीमहागणपतिर्देवता ॐ गं गणपतये नमः एकदन्ताय विद्महे
धीमहि तन्नो दन्ति प्रचोदयात् एकदन्तं चित्रहस्तं पाशमङ्कुशधारणं रथं च वरदं हस्तार्बिभ्राणं मूषिकध्वजं रक्तं लम्बोदरं शोर्पकर्णकं रक्तवासं रक्तगन्धानुलिप्तान् पुष्पैस्तभूषितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च दृष्ट्यादौ प्रकृते पुरुषात् परमेवं ध्यायति योन्नित्यं स योगी योगिनां वरः नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्तेऽस्तु लम्बोदराय करन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः ॐ नमस्ते त्वं प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव केवलं कर्तासि कल्पितं ब्रह्मासि त्वं साक्षादात्मासि नित्यम् अर्धं वच्मि सत्यं वच्मि यावत्त्वं माम् अवक्तारम् अवश्रोतारम् अवधातारम् अवधाता जानमशिष्योपश्चात्तातव पुरस्तातवोत्तरात्तातव दक्षिणात्तातव चोर्ध्वात्तातवाधरात्तातव सर्वतो मां पाहि पाहि समन्तात्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयि त्वं ब्रह्ममयः दादितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगर्दं त्वत्तो जायते सर्वं जगर्दं त्वत्तस्तिष्ठति सर्वं जगर्दं त्वैलयमेष्यति नवातं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारे नित्यं त्वं शक्तित्रयात्मकः त्वाङ्ग्योगिनोऽध्यायन्ति नित्यं त्वं ब्रह्मा त्वं रुद्रत्वमिन्द्रत्वम् अग्नित्वं वायुत्वं सूर्यत्वं चन्द्रमा त्वं ब्रह्म भूर्भुवस्वरों गणादीन् पूर्वमुच्चार्य वर्णादीन् तदनन्तरम् अनुस्वारप्रतरहार्धेन्दुलसिदन्तारेण रुद्धं एतत्तौ गकारपूर्वरूपमकारो मध्यमरूपमनुस्वारज्ञान्त्यरूपम् इन्दरोत्तररूपं नादसन्धानं संहिता सन्धिः सैषागणेश विद्यागणकरुषेण जरुद्गायत्री छन्दः श्रीमहागणपतिर्देवतां गणपतये नमः एकदन्ताय विद्महे वक्रतुण्ड तन्नो दन्ति प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमङ्कुशधारणं रथं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शोर्पकर्णकं रक्तवासं रक्तगन्धा रक्तपुष्पैस्तभूषितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च रुट्यादौ प्रवृते पुरुषात् परमेवं ध्यायति योन्नित्यं स योगी योगिनां वरः नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्तेऽस्तु लम्बोदराय एकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः ॐ भद्रं कर्णे पितॄण्यामधव गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यम् अर्धं वच्मि सत्यं वच्मि यावत्त्वं माम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्योपश्चात्तातव पुरस्तातवोत्तरात्तातव दक्षिणात्तातव चोर्ध्वात् अवाधरात्तातु सर्वतो मां पाहि पाहि समन्तात्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयि त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि सर्वं जगर्दं वै प्रत्येति त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारे स्थितो नित्यं त्वं शक्तित्रय त्वाङ्ग्योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुत्वं रुद्रत्वमिन्द्रत्वम् अग्नित्वं वायुत्वं सूर्यत्वं चन्द्रमा त्वं ब्रह्म भूर्भुवस्वरों गणादीन् पूर्वमुच्चार्य वर्ण तदनन्तरम् अनुस्वारप्रतरहार्धेन्दुलसितं तारेण रुद्धं एतत्तव मनुस्वरूपं गकारः पूर्वरूपमकारो मध्यमरूपमनुस्वार रूपं बिन्दुरुत्तररूपं नादसन्धानं संहिता सन्धिः सैषा गणेश विद्यागणकरुषेण चरुद्गायत्री छन्दः श्रीमहा ॐ गं गणपतये नमः देवं जगत्कारणमच्युतम् आविर्भूतं च दृष्ट्यादौ प्रकृते पुरुषात् परमेवं ध्यायति योन्नित्यं स योगी योगिनां वरः नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्तेऽस्तु लम्बोदराय एकदन्ताय विघ्नविनाशने शिवसुताय श्रीवरदमूर्तये नमो नमः ॐ लं नमस्ते प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं मृतं वच्मि सत्यं वच्मि यावत्त्वं माम् अवोत्तरात्तातव दक्षिणात्तातव चोर्ध्वात्तातवाधरात्तातु सर्वतो मां पाहि पाहि समन्तात्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयि त्वं ब्रह्ममयः त्वं सच्चिदानन्दमयि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगर्दं त्वत्तो जायते सर्वं जगर्दं त्वत्तस्तिष्ठति सर्वं जगर्दं त्वैलयमेष्यति सर्वं जगर्दं त्वयि प्रच्येति रापो नलो निलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारे स्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वाङ्ग्योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुत्वम् इन्द्रत्वम् अग्नित्वं वायुत्वं सूर्यत्वं चन्द्रमा त्वं ब्रह्म भूर्भुवस्वरों गणादीन् पूर्वमुच्चार्य वर्णादीन् तदनन्तरम् अनुस्वारप्रतरहार्धेन्दुलसितं तारेण रुद्धं एतत्तव मनुस्वरूपं गकारः पूर्वरूपमकारो
अनुस्वारस्याञ्च रूपं बिन्दुरुत्तररूपं नारस्सन्धानं संहिता सन्देहि सैषा गणेश विद्यागणकरुषेण जरुद्गायत्रे छन्दः श्रीमहागणपतिर्देवतावं गुं गणपते नमः एकदन्ताय विद्महे वक्रतुण्डाय तन्नो दन्तिं प्रचोदयात् एकदन्तं च द्रोस्तम्पाशमङ्कुशधारणं रथं च वरदं हस्तैर्बिभ्राणं मोचकध्वजं रक्तं लम्बोदरं शोर्पकर्णकं रक्तवासं रक्तकन्धानुलिप्ताङ्ग भक्तानकं पिनन्देवं जगत्कारणमच्युतमाविर्भूतं च धृत्यादौ प्रकृते पुरुषात् परं येवं ध्यायति यो नित्यं स योगी योगिनां वरः नमो व्रातपतेन रायेकदन्ताय विघ्नविनाशने शिवसुदाय श्रीवरदमूर्तये नमो नमः वोल्लं नमस्ते गणपतये त्वं प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं मृतं वच्मे सत्यं वच्मे अव त्वं मां वक्तारं श्रोतारं अवदातारं अवानुजानमवशिष्योपश्चात्तातौ पुरस्तातवोत्तरात्तातव दक्षिणात्तातव च ऊर्ध्वात्तातवाधरात्तातु सर्वतो मां पाहि पाहि समन्तात्वं वाङ्मयस्त्वं त्वमानन्दमयि त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमया विज्ञानमयोऽसि सर्वं जगदन्त्वत्तो जायते सर्वं जगदन्त्वत्तस्तिष्ठति सर्वं जगदन्त्वैलैमेषति सर्वं जगदन्त्वयि प्रचेते त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारे स्थितो नित्यं त्वं शक्तित्रयात्मकः त्वाङ्ग्योगिनोऽध्यायेन्द्र नित्यं त्वं ब्रह्मा त्वं विष्णुत्वं रुद्रत्वम् इन्द्रत्वम् अग्नित्वं वायुत्वं सूर्यत्वं निर्मात्वं ब्रह्मभूर्भुवस्वरम् इन पूर्वमुच्चार्य वर्णादि इन्द्रनन्तरम् अनुस्वारप्रतनहार्धेन्दुलसितं तारेण रुद्धं यदत्तौ मनुस्वरूपं गकारपूर्वरूपमकारो मध्यमरूपम् अनुस्वारस्यान्त्यरूपं बिन्दुर् नारस्सन्धानं संहिता सन्देह ईशा गणेश व्याकरणकरुषेण चतुर्गायत्रे वदन्ति प्रचोदयात् एकदन्तं च द्रुहस्तम्भाशमङ्कुशधारणं रथं च वरदं हस्तैर्बिभ्राणं मोषकध्वजं रक्तं लम्बोदरं शोर्पकर्णकं रक्तवासं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुभूषितं भक्ता देवं जगत्कारणमच्युतम् आविर्भूतं च दृष्ट्यादौ प्रकृते पुरुषात् परं येवं ध्यायति यो नित्यं स योगी योगिनां वरः नमो व्रातपतये नमो गणपतये नमो प्रमथपतये नमस्ते अस्तु लम्बो एकदन्ताय विघ्नविनाशने शिवसुदाय श्रीवरदमूर्तये नमो नमः ॐ लं नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि यादात्मासि नित्यं मृतं वच्मे सत्यं वच्मे अव त्वं मां मम वक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुजानमवशिष्योपश्चात्तातौ पुरस्तात् उत्तरात्तातव दक्षिणात्तातव च ऊर्ध्वात्तातवाधरात्तातु सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं जन्मयः त्वमानन्दमयि त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदन्तात्तो जायते सर्वं जगदन्तात्तस्तिष्ठति सर्वं जगदन्त्वैलैमेषति सर्वं जगदन्त्वयि प्रचेति त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवस्वरं गणादीन् पूर्वमुच्चार्य वर्णादीन् तदन्तरम् अनुस्वारपरतरहार्धेन्दुलसितं तारेण रुद्धं एतत्तौ मनुस्वरं गारपूर्वरूपं मकारो मध्यमरूपम् अनुस्वारस्यान्त्यरूपं बिन्दुरुत्तररूपं नारस्सन्धानं संहिता सन्देहि सैषा गणेश विद्यागणकरुषेण चतुर्गायत्रे छन्दः श्रीमहा देवतावं गं गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् एकदन्तं च द्रुहस्तम्भाशमङ्कुशधारणं रथं च वरदं हस्तैर्बिभ्राणं रक्तं लम्बोदरं शोर्पकर्णकं रक्तवासं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुभूषितं भक्तानकं पिनन्देवं जगत्कारणमच्युतम् आविर्भूतं च दृष्ट्यादौ प्रकृते पुरुषात् परं एवं ध्यायति यो नित्यं स योगी योगिनां वरः नमो व्रातपतये नमो गणपतये नमो प्रमथपतये नमस्ते अस्तु लम्बोदराय एकदन्ताय विघ्नविनाशने शिवसुदाय श्रीवरदमूर्तये नमो नमः ॐ लं नमस्ते हर्तासि त्वमेव सर्वं कल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं मृतं वच्मे सत्यं वच्मे अव त्वं मां मम वक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुजानमवशिष्योपश्चात् पुरस्तातवोत्तरात्तातव दक्षिणात्तातव च ऊर्ध्वात्तातवाधरात्तातु सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं जन्मयः त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदन्तात्तो जायते सर्वं जगदन्तात्तस्तिष्ठति सर्वं जगदन्त्वैलयमेष्यति वै प्रचेते त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारे स्थितो च नित्यं त्वं शक्तित्रयात्मकः
योगिनोऽध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुत्वं रुद्रत्वम् इन्द्रत्वम् अग्नित्वं वायुत्वं सूर्यत्वं चन्द्रमात्वं ब्रह्म भूर्भुवस्तु वरों गणादीन् पूर्वमुच्चार्य तदनन्तरम् अनुस्वारपरतरः अर्धेन्दुलसितं तारेण रुद्धं ये तत्तौ मनस्वरूपं गकारः पूर्वरूपं मकारो मध्यमरूपम् अनुस्वारान्त्यरूपं बिन्दुरुत्तररूपं नारस्सन्धानं संहिता सन्देः सैषागणेश विद्यागणकरुषेण जगद्गायत्रे छन्दः श्रीमहागणपतिर्देवता ॐ गं गणपतये नमः एकदन्ता कृतन्दाय धीमहि तन्नो दन्ति प्रचोदयात् एकदन्तं चतुर्हस्तम्भाषमङ्कुशधारणं रथं च मृतं हस्तैर्बुभ्राणं मोषगध्वजं रक्तं लम्बोदरं शोर्पकर्णकं रक्तवासं रक्तगन्धा रक्तपुष्पैः सुभूषितं भक्तानकम्पिनं दैवं जगत्कारणमच्युतम् आविर्भूतं च त्रुट्यादौ प्रकृते पुरुषात् परं एवं ध्यायति योनित्यं स योगी योगिनां वरः नमो व्रातपतये नमो गणपतये नमो प्रमथपतये अस्तु लम्बोदराय एकदन्ताय विघ्नविनाशने शिवसुताय श्रीवरदमूर्तये नमो नमः पृथ्वी शान्ता शान्ता सामे शान्ता शान्तगायना शान्तं तन्मे शान्तं शान्त पृथ्वी शान्तिरन्तरिक्षकं शान्तिर्जौ शान्तिर्धिशान्तिरवान्तरदिशा शान्तिरग्निशान्तिर्वायुश्शान्तिरादित्यश्शान्तिश्चन्द्रमा शान्तिर्नक्षत्राणि शान्तिरापश्शान्तिरोषधयश्शान्ति वनस्पतयश्शान्तिर्गौश्शान्तिरजा शान्तिरश्वशान्तिपुरुषशान्तिर्ब्रह्म शान्तिर्ब्राह्मणशान्तिश्शान्तिरेव शान्तिश्शान्तिर्मेऽस्तु शान्तिः तयाहकं शान्त्या सर्वशान्त्यामक्यन्द्वपदेजरुष्पदेज शान्तिं करोमि शान्तिर्मेऽस्तु शान्तिः हच्रे चक्रे चतुर्चतुरपमेदित्यादुतरपमेदित्यादनमोत्तिष्ठन्तमनोत्तिष्ठन्तमामागुश्रेश्च हरेश्चतुर्चतुरपमेधा प्रतिष्ठाध्यात्तर्मश्चैदानि मामाः सुदायुषास्वायुषो दोषदीनागुमरसेनोत्पर्जन सुस्पेणोदस्थामृतागुमनो तच्चक्षुर्देवहि तम्बुरस्तात् शुक्रमुच्चरदपश्येम शरदच्छतम् जीवेम शरदच्छदं नन्दाम शरदच्छदं मोदाम शरदच्छदं भवाम शरदच्छदं शृण्वाम शरदच्छदं प्रप्रवाम शरदास्याम शरदोक्तमेवदगान्महदोर्णवा विभ्राजमानसरस्य मध्यात्मावृषभोलोहिताख्य सूर्याविपश्चिन्मनसा प्रातो ब्रह्मणश्चोदन्यसि ब्रह्मण आणीस्तो ब्रह्मण आवब्रह्मधारतेयं पृथिवी ब्रह्मणा महीधारतमेनेन महदन्तरिक्षं दिवन्दाधार पृथिवीकं तदेवाङ्गिरहं मेरदन्धारयाणि मामद्वेदोहति विस्तृतो मेधामनीषेमाभिषेदागुं समीचे भूतस्य भव्यस्याविर्जय सर्वमायुरयाणि सर्वमायुराभिर्वेनिवेदोन्वनाप्यै मरोदमेदादोत्रमहित्रोदात् ब्रह्मप्रावारिपतन्नमः शान्तत्यं गातुं यज्ञाय गातुं यज्ञपते देवी शान्ति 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 ओं जन्ना मित्रस्य मृणा जन्ना भवत्पुर्यान्द्र भरजन्ना विष्णु नमस्ते वायुत्वमृत्यक्षं ओं शान्ति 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 ओं सहना भवतु सहनो भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ओं शान्ति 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 ओं सहना भवतु सहनो भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ओं शान्ति शान्ति शान्तिः ओं भद्रं कर्णे पितॄणां देवा भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैः स्तुष्टवागुंसस्तनोभिः विषेम देवहि तङ्गिदायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति न पूषा विश्वमेधाः स्वस्ति नस्तार्क्ष्यारिष्टनेमिः स्वस्ति न बृहस्पतिर्दधातु ओं शान्ति शान्ति शान्तिः ओं सहना भवतु सहनो भुनक् सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ओं शान्ति शान्ति शान्तिः ज्येष्ठाय नमः श्रेष्ठाय नमः रुद्राय नमः कालाय नमः कलविकरणाय नमः बलविकरणाय नमः ओं सुमुखाय नमः ओं कपिलाय नमः ओं लंबोदराय नमः ओं विघ्नराजाय नमः ओं धूमकेतवे नमः ओं फालचंद्राय नमः ओं वक्रतुंडाय नमः ओं हेरंबाय नमः ओं सर्वसिद्धिप्रदायकाय नमः श्री विजय गणपति स्वामिने नमो नमः आघ्रेयः सर्वदेवानां धूपोऽयं प्रतिगृह्यताम् साज्यमे कार्ति संयुक्तं बन्धिना योजितं प्रियो भक्त्या दीपं प्रयच्छामि देवाय परमात्मने श्री विजय गणपति स्वामिने नमः धूपदीपानन्तरं शुद्धाचमनीयं समर्पयामि
ॐ उदानाय स्वाहा ॐ समानाय स्वाहा अग्निं नक्षत्रं देवमिन्द्रियौ हविरासञ्जुहोतना यस्येमा विश्वा भुवनानि सर्वा अग्निर्नो देवस्वभिते ददातु विश्वरूपा बृहते चित्रभानुः तानो यज्ञस्य यथा दिवेम शरदस्य वीराः विश्वारूपाणि प्रतिमोदमानः प्रिया देवानामुपयातु यज्ञो ॐ अघोरेभ्यो तघोरेभ्यो घोरघोरतरेभ्यः सम्राजञ्च विराजञ्चाभिश्रीर्याचनो गृहे साम्राज्यं भोज्यं त्वाराज्यं वैराज्यं पारमेष्ट्यगो राज्यं महाराज्यमाधिपत्यं वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसस्तु पारे सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वाभिवदनु यदास्ते श्रीविजयगणपतिस्वामिने नमः आनन्दकर्पूरसुन्दरदिव्यनीराजनौ दर्शयामि नीराजनानन्तरं शुद्धाचमनीयं समर्पयामि नमस्करोमि जय बोलो गणेश महाराज के लंबोदरस्य विकटो विघ्नराजो गणाधिपः धूमकेतुर्गणाध्यक्षः फालचन्द्रो गजाननः वक्रतुण्डशूर्पकर्णो हेरम्बस्कन्दपूर्वजः तत्पुरुषाय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते अस्तु लंबोदराय एकदन्ताय विघ्न शिवसुदाय श्रीवरदमूर्तये नमो नमः अस्तु सदा शिवो समस्त राजोपचार भक्त्योपचार शक्त्योपचार पूजान् समर्पयामि ताम्यार् सत्यो वन्दे नमच्युतं मन्त्रहीनं क्रियाहीनं भक्तिहीनं गणाधिपा यत्पूजितं मया देवा परिपूर्णं तदस्तु ते न्यायेन मार्गेण महिषाः गोब्राह्मणेभ्यः शुभमस्तु नित्यं लोकाः समस्ताः सुखिनो भवन्तु
జై. యథాచనః దధిక్రావణ్ణో